Hi friends, welcome back to my YouTube channel all in one Nashik. First time ನನ್ನ ವೀಡಿಯೋ ನೋಡ್ತಿದ್ರೆ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹಾಗೆ ಬೆಲ್ ಐಕನ್ ಆಲ್ ಅಷ್ಟೊಂದು ಪ್ರೆಸ್ ಮಾಡಿ. ತುಂಬ ದಿವಸ ನಂತರ ಒಂದು ವಿಡಿಯೋ ಹಾಕ್ತಾ ಇದ್ದೇನೆ. ಏನಂದರೆ ನಮ್ಮ ಅಳಿಕೆ ಹತ್ತಿರ ಜಡ್ಡು ಅಂತ ಇದೆ, ಮನೆ ಹೆಸರು ಜಡ್ಡು ಅಂತ. ನಮ್ಮ ಅಲ್ಲಿ ಮಧ್ಯಾಹ್ನ ಗಣಪತಿ ಹವನ ಮತ್ತು ಶಿವಪೂಜೆ, ಹಾಗೆ ರಾತ್ರಿ ಸತ್ಯನಾರಾಯಣ ಪೂಜೆ ಮತ್ತು ದುರ್ಗಾ ಪೂಜೆ ನಿನ್ನೆ ರಾತ್ರಿ ನಡೆದಿತ್ತು. ಹಾಗೆ ಅದರ ವಿಡಿಯೋ ತುಣುಕುಗಳು ನಿಮಗಾಗಿ. ಓಕೆ. ॐ विग्रहाय नमः, ॐ उग्राय नमः, ॐ संवत्सराय नमः, ॐ वत्साय नमः, ॐ विश्रामाय नमः, ॐ विश्वदक्षिणाय नमः, ॐ विस्ताराय नमः, ॐ कालस्थानाय नमः, ॐ प्रमाणाय नमः, ॐ वीराय बीजाय नमः, ॐ रक्ताय नमः, ॐ रक्ताय नमः, ॐ महाकोशाय नमः, ॐ महाभोगाय नमः, ॐ महागणाय नमः, ॐ अनिपिण्डाय नमः, ॐ सविष्टाय नमः, ॐ अभुवे नमः, ॐ ब्रह्मलोकाय नमः, ॐ महामहाय नमः, ॐ नक्षत्रदेवाय नमः, ॐ नक्षत्रदेवाय नमः, ॐ समाय नमः, ॐ कामाय नमः, ॐ सवीनाय नमः, ॐ यज्ञाय नमः, ॐ विद्याय नमः, ॐ महेन्द्राय नमः, ॐ सवे नमः, ॐ सत्याय नमः, ॐ सदानन्दे नमः, ॐ सत्सवे नमः, ॐ दत्तात्रेय नमः, ॐ सत्याय नमः, ॐ ज्ञानाय नमः, ॐ सुखमाय नमः, ॐ सुखाय नमः, ॐ सुमुखाय नमः, ॐ सूक्ष्माय नमः, ॐ सुघोषाय नमः, ॐ सुखदाय नमः, ॐ सुधीर् नमः, ॐ मनोहराय नमः, ॐ लक्ष्मणाय नमः, ॐ वीरबाहवे नमः, ॐ विराटाय नमः, ॐ साक्षाय नमः, ॐ सवसाय नमः, ॐ व्याघ्रे नमः, ॐ एकात्मने नमः, ॐ धैर्यब्रह्मणे नमः, ॐ स्तराय नमः, ॐ वत्सलाय नमः, ॐ वत्सले नमः, ॐ परम्पाय नमः, ॐ धनेश्वराय नमः, ॐ धर्मपते नमः, ॐ धर्मपते नमः, ॐ धर्मिणे नमः, ॐ सते नमः, ॐ असते नमः, ॐ शराय नमः, ॐ अक्षराय नमः, ॐ अविज्ञानाय नमः, ॐ सहस्रांशवे नमः, ॐ विधात्रे नमः, ॐ प्रवचनाय नमः, ॐ महात्मेय नमः, ॐ सतीर्थाय नमः, ॐ सिंहाय नमः, ॐ भूतमहेश्वराय नमः, ॐ आदिदेवाय नमः, ॐ महादेवाय नमः, ॐ देवेशाय नमः, ॐ देवगुरुवे नमः, ॐ उत्तराय नमः, ॐ गोपते नमः, ॐ रोष्णे नमः, ॐ ज्ञानगम्याय नमः, ॐ प्राणाय नमः, ॐ शरीरभूते नमः, ॐ भोगवे नमः, ॐ सत्यवीराय नमः, ॐ भूरिकल्याय नमः, ॐ सोमाय नमः, ॐ अमृताय नमः, ॐ मौनाय नमः, ॐ भूते नमः, ॐ बुधत्वाय नमः, ॐ वीर्याय नमः, ॐ विजयाय नमः, ॐ सत्यसन्धाय नमः, ॐ दासार्थाय नमः, ॐ सात्वतपतये नमः, ॐ देवाय नमः, ॐ नीलासाक्षिणे नमः, ॐ साक्षिणे नमः, ॐ मुकुन्दाय नमः, ॐ अमितविक्रमाय नमः, ॐ अम्भोनिधे नमः, ॐ अनन्तात्मने नमः, ॐ भोगदिशाय नमः, ॐ अन्तकाय नमः, ॐ निजाय नमः, ॐ महारथाय नमः, ॐ स्वाभावाय नमः, ॐ तारमित्राय नमः, ॐ प्रमोदाय नमः, ॐ आनन्दाय नमः, ॐ नन्दनाय नमः, ॐ नन्दाय नमः, ॐ सत्यधर्मणे नमः, ॐ त्रिविक्रमाय नमः, ॐ महर्षेश्वराचार्याय नमः, ॐ प्रज्ञाय नमः, ॐ मेदिनीपते नमः, ॐ जातराय नमः, ॐ त्रिशाय नमः, ॐ महाचन्द्राय नमः, ॐ शतानन्दे नमः, ॐ महावराहाय नमः, ॐ गोविन्दाय नमः, ॐ विजयाय नमः, ॐ नरकान्तके नमः, ॐ दुष्टाय नमः, ॐ प्रियाय नमः, ॐ गमनाय नमः, ॐ मुक्ताय नमः, ॐ चक्रवाहराय नमः, ॐ वेदसे नमः, ॐ स्वान्दाय नमः, ॐ अजिताय नमः, ॐ कृष्णाय नमः, ॐ दृढाय नमः, ॐ शङ्करकृष्णाय नमः, ॐ अच्युताय नमः, ॐ गुणाय नमः, ॐ वासनाय नमः, ॐ वृक्षाय नमः, ॐ मुष्कराक्षाय नमः, ॐ महादेवे नमः, ॐ भगवते नमः, ॐ भगवते नमः, ॐ आनन्दिने नमः, ॐ रमानन्दे नमः, ॐ हरायुधाय नमः, ॐ आदित्याय नमः, ॐ ज्योतिरादित्याय नमः, ॐ सहिष्णुवे नमः, ॐ जगत्सत्तमाय नमः, ॐ सुधन्वने नमः, ॐ खण्डवधरे नमः, ॐ दारुणाय नमः, ॐ त्रिगुणाय नमः, ॐ दिवसे नमः, ॐ ॐ व्यासाय नमः, ॐ वाचस्पतये नमः, ओम निशान्ते नमः ओम सामुदाय नमः ओम शान्ते नमः ओम निर्वाणाय नमः ओम भेषजाय नमः ओम विषजे नमः ओम संन्यासकृते नमः ओम शमाय नमः ओम शान्ताय नमः ओम कृष्णाय नमः नमः ओम शान्ते नमः ओम परायणाय नमः ओम शुभाङ्गाय नमः ओम शान्तिदाय नमः ओम कृष्णे नमः ओम कुमुदाय नमः ओम सुरेशाय नमः ओम गोविन्दाय नमः ओम गोपते नमः ओम गोपते नमः ओम वृषभाख्याय नमः ओम वृषप्रियाय नमः ओम अनिवर्ते नमः ओम त्रिवृत्तात्मने नमः ओम संक्षेत्रे नमः ओम क्षेमृते नमः ओम शिवाय नमः ओम शिवतत्त्वे नमः ओम श्रीवासाय नमः ओम श्रीपतये नमः ओम शिवरामाय नमः ओम श्रीराय नमः ओम श्रीशाय नमः ओम श्रीनिवासाय नमः ओम श्रीदेवाय नमः ओम श्रीबाबाय नमः ओम श्रीधराय नमः ओम श्रीधराय नमः ओम श्रेयसे नमः ओम श्रीमते नमः ओम लोकप्रियाय नमः ओम स्वच्छाय नमः ओम सर्वाय नमः ओम स्वाध्याय नमः ओम नन्दये नमः ओम ज्योतिर्विश्वाय नमः ओम विद्यात्मने नमः ओम विधेयाय नमः ओम सत्कीर्तये नमः ओम चित्तसंशयाय नमः ओम देवाय नमः ओम सर्वतचक्षे नमः ओम ईशाय नमः ओम शाश्वतप्रदाय नमः ओम भूषणाय नमः ओम भूषणाय नमः ओम भूपाय नमः ओम किशोकाय नमः ओम शोकनाशनाय नमः ओम मुक्तिस्थिताय नमः ओम कपिलाय नमः ओम कुंभाय नमः ओम विशुद्धात्मे नमः ओम विशोधनाय नमः ओम अनिरुद्धाय नमः ओम अप्रतिरुद्धाय नमः ओम प्रद्युम्नाय नमः ओम अभिविक्रमाय नमः ओम कालदेवलिंगे नमः ओम वीराय नमः ओम शौर्याय नमः ओम श्रीकृष्णाय नमः ओम त्रिलोकात्मने नमः ओम त्रिलोकेशाय नमः ओम केशवाय नमः ओम केशविने नमः ओम माधवे नमः ओम कामदेवाय नमः ओम कामदेवाय नमः ओम कामिने नमः ओम शान्ताय नमः ओम तारकाय नमः ओम हरिदेवाय नमः ओम विष्णवे नमः ओम वीराय नमः ओम अनंताय नमः ओम धनवत्याय नमः ओम ब्रह्मण्याय नमः ओम ब्रह्मपते नमः ओम ब्रह्मणे नमः ओम ब्रह्मणे नमः ओम ब्रह्मविवर्धनाय नमः ओम ब्रह्मविदे नमः ओम ब्राह्मणाय नमः ओम ब्रह्मणे नमः ओम ब्रह्मज्ञाय नमः ओम ब्राह्मणप्रियाय नमः ओम महाक्रमाय नमः ओम महाब्रह्मणे नमः ओम महातेजसे नमः ओम मौर्याय नमः ओम महाकृतवे नमः ओम महायज्ञने नमः ओम महायज्ञाय नमः ओम महाहंसे नमः ओम प्रज्ञाय नमः ओम तवप्रियाय नमः ओम स्तोत्राय नमः ओम स्तुतये नमः ओम स्तोत्रे नमः ओम रणप्रियाय नमः ओम पूर्णाय नमः ओम पूरेभ्ये नमः ओम पुण्याय नमः ओम विजयेभ्याय नमः ओम नामयाय नमः ओम राजवाय नमः ओम कीर्तनाय नमः ओम श्रेयसे नमः ओम सुप्रदाय नमः ओम वासुदेवाय नमः ओम वासुदेवाय नमः ओम सर्वेश्वराय नमः ओम विजय नमः ओम सर्वदेवाय नमः ओम सर्वदेवाय नमः ओम सन्तानाय नमः ओम सर्वोदयाय नमः ओम पूर्णाय नमः ओम यशस्वाय नमः ओम सन्निवासाय नमः ओम श्रीरामाय नमः ओम भूतावासाय नमः ओम वासुदेवाय नमः ओम सर्वात्मनिलयाय नमः ओम अनन्ताय नमः ओम दर्पणे नमः ओम दर्पणाय नमः ओम दृप्ताय नमः ओम दुर्धराय नमः ओम परायणाय नमः ओम समुद्रे नमः ओम महामाते नमः ओम दीप्तमूर्तये नमः ओम भूमूर्तये नमः ओम नेत्रमूर्तये नमः ओम विविधाय नमः ओम शतमूर्तये नमः ओम शतांगाय नमः ओम एकाय नमः ओम एकाय नमः ओम प्रभाय नमः ओम काय नमः ओम लक्ष्मी नमः ओम यज्ञे नमः ओम तस्मै नमः ओम नमः ओम लोकनाथाय नमः ओम लोकनाथाय नमः ओम माधवाय नमः ओम भक्तवत्सलाय नमः ओम सुवर्णवर्णाय नमः ओम हेमांगाय नमः ओम परांगाय नमः ओम चंदनाय नमः ओम वीरघ्ने नमः ओम शर्माय नमः ओम शून्याय नमः ओम दास्ये नमः ओम चलाय नमः ओम नवाय नमः ओम मान्ये नमः ओम माधवाय नमः ओम मान्याय नमः ओम लोकस्वामिने नमः ओम त्रिलोकधृते नमः ओम सुमेधसे नमः ओम वेदजाय नमः ओम धन्याय नमः ओम सत्यवेदसे नमः ओम धराधराय नमः ओम तेजोजसाय नमः ओम विद्धराय नमः। ओम सर्वशक्तवताय नमः ओम वज्राय नमः ओम निग्रहाय नमः ओम व्यग्राय नमः ओम नैकशृङ्गाय नमः ओम गदाग्राय नमः ओम चतुर्मूर्तये नमः ओम चतुर्बाहवे नमः ओम चतुर्व्यूहाय नमः ओम चतुर्गतये नमः ओम चतुरात्मे नमः ओम चतुर्भावाय नमः ओम चतुर्वेदिने नमः ओम श्रमणाय नमः ओम क्षामाय नमः ओम श्रमणाय नमः ओम राजाय नमः ओम धर्मपुराय नमः ओम चतुर्वेदाय नमः ओम दण्डाय नमः ओम मैत्रे नमः ओम दमाय नमः ओम प्राणाय नमः ओम सर्वग्रहाय नमः ओम नेत्रे नमः ओम नियमाय नमः ओम यमाय नमः ओम सत्तोते नमः ओम सात्विकाय नमः ओम सत्याय नमः ओम सत्यधर्माय नमः ओम अभिमायाय नमः ओम प्रियाय नमः ओम अग्रहाय नमः ओम क्षेत्रे नमः ओम क्षेत्रप्रधाय नमः ओम विहाय नमः ओम योगे नमः ओम रूपये नमः ओम तपुजे नमः ओम विभवे नमः ओम नमः नमः ओम उद्रोचनाय नमः ओम सूर्याय नमः ओम शतशीर्षाय नमः ओम उद्रोचनाय नमः ओम अंताय नमः ओम तपुजे नमः ओम भोक्त्रे नमः ओम सुखदाय नमः ओम एकदाय नमः ओम रुद्राय नमः ओम अतिर्विण्णाय नमः ओम दारस्ये नमः ओम पुष्पाय नमः ओम मंगलाय नमः ओम सनातने नमः ओम सनातनाय नमः ओम शिवाय नमः ओम भवाय नमः ओम प्रियाय नमः ओम सत्यदाय नमः ओम सत्यदाय नमः ओम सत्ये नमः ओम सत्यदाय नमः ओम सत्यदाय नमः ओम अरुद्राय नमः ओम कुंडले नमः ओम चक्रिणे नमः ओम विक्रमे नमः ओम भूतिशासनाय नमः ओम सर्वात्माय नमः ओम सत्यनाय नमः ओम विद्याय नमः ओम सर्वेशाय नमः ओम पूर्वाय नमः ओम केशवाय नमः ओम विद्याय नमः ओम व्यक्तिनाय नमः ओम चरणाय नमः ओम विद्योत्तमाय नमः ओम विद्याय नमः ओम विद्योत्तमाय नमः ओम ताराय नमः ओम विद्योत्तमाय नमः ओम दुर्गाय नमः ओम वीरभ्ये नमः ओम अर्चनाय नमः ओम सत्योय नमः ओम जीवनाय नमः ओम पर्योपदाय नमः ओम अनंतरूपाय नमः ओम नमः ओम हितमन्दिरे नमः ओम व्यापाय नमः ओम चतुरस्राय नमः ओम वेदाय नमः ओम विविधाय नमः ओम ज्ञानाय नमः ओम दिशाय नमः ओम अनादये नमः ओम भूर्भुवः नमः ओम सरस्वती नमः ओम सुवीराय नमः ओम विश्रामदाय नमः ओम जननाय नमः ओम जननमाय नमः ओम भीमाय नमः ओम भीमाय नमः ओम आधारविद्याय नमः ओम धात्रे नमः ओम पुष्पाय नमः ओम प्रजागराय नमः ओम अपूर्णाय नमः ओम राजाय नमः ओम देवाय नमः ओम वनाय नमः ओम ब्रह्मणाय नमः ओम प्राणाय नमः ओम प्राणपते नमः ओम प्राणजीवनाय नमः ओम तत्त्वाय नमः ओम तत्त्वे नमः ओम एकात्मे नमः ओम जन्ममृत्युजातकाय नमः ओम भूर्भुवस्सर्वे नमः ओम ताराय नमः ओम विष्णवे नमः ओम विरामाय नमः ओम यज्ञाय नमः ओम यज्ञवे नमः ओम यज्ञवे नमः ओम यज्ञांगाय नमः ओम यज्ञवाहनाय नमः ओम यज्ञवृते नमः ओम यज्ञवृते नमः ओम यज्ञिने नमः ओम यज्ञवृते नमः ओम यज्ञसाधनाय नमः ओम यज्ञांतकृते नमः ओम यज्ञभुजाय नमः ओम अन्नाय नमः ओम अन्नादाय नमः ओम आत्मयोगिने नमः ओम द्वैत्याताय नमः ओम वैखानाय नमः ओम सामगानाय नमः ओम देवकीनंदनाय नमः ओम सृष्टे नमः ओम गिरीशाय नमः ओम पापनाशाय नमः ओम शंकरते नमः ओम नंदकिने नमः ओम शक्तिने नमः ओम शांतरत्ने नमः ओम रामराय नमः ओम रामाय नमः ओम सोऽध्याय नमः ओम सर्वब्रह्माण्डाय नमः लक्ष्मी सीता नारायणार्पणमस्तु। श्री विश्वात्मामात्रं समर्पयामि। नाम्नां कैमुक्तं नाम्नां काल्तं यद्दिव्यं विश्वनाथमुदीर्यं यत्पटे यात्रापि सर्वपापे प्रमुच्यते अष्टमेकसहस्रं फलं भवति नित्यं पठतां सर्वभावेन विद्या महती भवेत् जायते महदैश्वर्यं सर्वशत्रुविनाशनं देहान्ते परं स्थानं वैकुण्ठाख्यं भवेत्। नमो अनन्ताय सहस्रमूर्ते सहस्रपादाय सहस्रनाम्ने सहस्रकोटिधारिणे नमः। तदक्षरमधिभ्रष्टां मात्रा एतोऽयं भवेत् तत्सर्वं क्षमतां देवा लक्ष्मी श्री नारायणाय नमः नामार्चनं समर्पयामि। अतः अङ्गपूजां करिष्ये। ॐ सत्यदेवाय नमः पादौ पूजयामि। ॐ सत्यात्मे नमः गुरुं पूजयामि। ॐ सत्यानिधे नमः जाम्ये पूजयामि। ॐ सत्याधीशाय नमः गुरुं पूजयामि। ॐ सत्यरूपाय नमः कृष्णं पूजयामि। ॐ सत्यदेव्याय नमः शिवं पूजयामि। ॐ सत्यदेवाय नमः गतिं पूजयामि। ॐ सत्योग्राय नमः उदरं पूजयामि। ॐ सत्यधर्माय नमः हृदयं पूजयामि। ॐ सत्यकामाय नमः पार्श्वं पूजयामि। ॐ सत्येन्द्राय नमः हृदयं पूजयामि। ॐ सत्यकामाय नमः स्कन्धौ पूजयामि। ॐ सत्यरूपाय नमः सत्यं पूजयामि। ॐ सत्यदेव्याय नमः निधनं पूजयामि। ॐ सत्यगते नमः गतिं पूजयामि। ॐ सत्योग्राय नमः उदरं पूजयामि। ॐ सत्यधर्माय नमः हृदयं पूजयामि। ॐ सत्यकामाय नमः पार्श्वं पूजयामि। ॐ सत्येष्ठाय नमः हृदयं पूजयामि। ॐ सत्यपरायणाय नमः स्कन्धौ पूजयामि। ॐ सत्यशौर्याय नमः बाहुं पूजयामि। ॐ सत्याख्याय नमः स्थानं पूजयामि। ॐ सत्यसन्तुष्टाय नमः कण्ठं पूजयामि। ॐ सत्योपेताय नमः उदरं पूजयामि। ॐ सत्याग्राय नमः नासिकां पूजयामि। ॐ सत्यधर्माय नमः श्रोत्रे पूजयामि। ॐ सत्यपूर्णाय नमः नेत्रे पूजयामि। ॐ सत्योग्राय नमः भ्रूं पूजयामि। ॐ सत्यानुराय नमः भ्रूमध्यं पूजयामि। ॐ सत्योग्रे नमः लाटं पूजयामि। ॐ सत्यग्रारूपे नमः शिरः पूजयामि। चण्डपूजां पूजयामि। पुष्पपूजां करिष्ये। ॐ सत्यदेवाय नमः करवीरपुष्पं पूजयामि। ॐ सत्यात्मे नमः जाजीपुष्पं पूजयामि। ॐ सत्यनिधे नमः चम्पकापुष्पं पूजयामि। ॐ सत्यसङ्कल्पाय नमः बकुलपुष्पं पूजयामि। ॐ सत्यरूपाय नमः कल्लारपुष्पं पूजयामि। ॐ सत्यसेव्याय नमः शामन्तिकापुष्पं पूजयामि। ॐ सत्यवर्याय नमः मल्लिकापुष्पं पूजयामि। ॐ सत्योग्राय नमः गिरवन्तिकापुष्पं पूजयामि। ॐ सत्यधर्माय नमः गिरिगिरिकापुष्पं पूजयामि। ॐ सत्यकामाय नमः तदेवपुष्पं पूजयामि। ॐ सत्येष्ठाय नमः पारिजातपुष्पं पूजयामि। ॐ सत्यपरायणाय नमः पद्मापुष्पं पूजयामि। ॐ सत्यसूर्याय नमः कुन्तपुष्पं पूजयामि। ॐ सत्याख्याय नमः मालतीपुष्पं पूजयामि। ॐ सत्यसन्तुष्टाय नमः केतकीपुष्पं पूजयामि। ॐ सत्यवेदाय नमः मुक्तापुष्पं पूजयामि। ॐ सत्याक्षराय नमः पाटलेपुष्पं पूजयामि। ॐ सत्यधर्माय नमः अशोकपुष्पं पूजयामि। ॐ सत्यपूर्णाय नमः पूगपुष्पं पूजयामि। ॐ सत्योग्राय नमः डाडिमापुष्पं पूजयामि। ॐ सत्यानन्दाय नमः देवदारुपुष्पं पूजयामि। ॐ सत्यौषधे नमः सुगन्धराजपुष्पं पूजयामि। ॐ सत्यग्रामोत्तमे नमः कमलपुष्पं पूजयामि। लक्ष्मी श्रीकृष्णस्वामिने नमः सर्वाणि पुष्पाणि समर्पयामि। अथ पत्रपूजां करिष्ये। पत्रगजा ॐ सत्यदेवाय नमः तुलसीपत्रं पूजयामि। ॐ सत्यात्मे नमः जाजीपत्रं पूजयामि। ॐ सत्यनिधे नमः सम्पदापत्रं पूजयामि। ॐ सत्यसङ्कल्पाय नमः बिल्वपत्रं पूजयामि। ॐ सत्याधीशाय नमः दूर्वायुधं पूजयामि। ॐ सत्यरूपाय नमः जगन्तिकापत्रं पूजयामि। ॐ सत्यदेव्याय नमः भगवत्पत्रं पूजयामि। ॐ सत्यरुद्राय नमः धर्मपत्रं पूजयामि। ॐ सत्योग्राय नमः करवीरपत्रं पूजयामि। ॐ सत्यधर्माय नमः गुप्तक्रान्तिपत्रं पूजयामि। ॐ सत्यकामाय नमः मातृपत्रं पूजयामि। ॐ सत्येष्ठाय नमः मुदितापत्रं पूजयामि। ॐ सत्यपरायणाय नमः जगन्तिकापत्रं पूजयामि। ॐ सत्ययोग्याय नमः अपामार्गपत्रं पूजयामि। ॐ सत्याख्याय नमः पारिजातपत्रं पूजयामि। ॐ सत्यसन्तुष्टाय नमः जारिणापत्रं पूजयामि। ॐ सत्यवेदाय नमः हृदयपत्रं पूजयामि। ॐ सत्याक्षराय नमः देवतापत्रं पूजयामि। ॐ सत्यधर्माय नमः चण्डीपत्रं पूजयामि। ॐ सत्येश्वराय नमः आमलपत्रं पूजयामि। ॐ सत्यानन्दाय नमः पटपत्रं पूजयामि। ॐ सत्योग्रे नमः कमलपत्रं पूजयामि। ॐ सत्यरूपिणे नमः वेणुपत्रं पूजयामि। श्रीकृष्णस्वामिने नमः पत्रपूजां पूजयामि। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात्। ॐ जातवेदसे वेदसे सुनवामसो मम राति यतो निदहाति वेदः स नः परिषदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्ति विरति दुर्गाणि विश्वा पोश्च पृथ्वी बहुदान भुर्वी भवातोकायतनयाय शंयोः विश्वानि नो दुर्गः जातवेदस्सिन्धुं दधावादुरितातिपर्षि अग्ने अत्रिवं मनसा गृणानोऽस्माकं बोध्यविता तनूनाम् प्रतनाहितगुं सहमानमुग्रभक्तिगुं भुवेम परमात् सदस्थात् स नः परिषदति दुर्गाणि विश्वाख्यावद्देवो अतिदुरितात्यग्निः प्रत्नोषि कवीभ्यो अध्वरेषु सनाच्च होतानव्यश्च तत्सि स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगवायजस्व गोभिर्युष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीर्लोकैकमादयन्ताम् राजाधिराजाय प्रसह्य साहिने नमो भजं वैश्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः। पर्याप्त्यानन्तरायाय सर्वस्तोमोतिरात्रमुत्तममहद्भवति सर्वस्याप्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति। यो वेदादोस्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरीरस्य यः परः स महेश्वरः। समष्टवर्णाश्चरन्ति नो नरोऽस्माकमिन्द्ररथिनो जयन्तो यथा हतद्वसवदौर्यं जित्पदिशिताममुञ्चताय जत्राः एवात्मस्मत्प्रमुञ्चाप्यगुंहः प्रातार्यस्य प्रसरान्मायुः। सत्याः सन्तु सन्तु सत्याः सत्याः सन्तु यजमानस्य यजमानस्य सन्तु सत्याः सत्याः सन्तु यजमानस्य सन्तु यजमानस्य यजमानस्य सन्तु सन्तु यजमानस्य कामाः कामाः यजमानस्य सन्तु सन्तु यजमानस्य कामाः यजमानस्य कामाः कामाः यजमानस्य यजमानस्य कामाः कामा इति कामाः। ॐ धाता रातिः सवितेदं जशन्तां प्रजापतिर्निधिपतिर्नो अग्निः त्वष्टा विष्णुः प्रजया सुगुम्रराणो यजमानाय द्रविणं दधातु। भवति यतायुः पुरुषस्तेन्द्रियायुष्येवेन्द्रिये प्रतिष्ठति।